नमो भगवते वासुदेवाय। ध्यानश्लोकम्। सान्द्रानन्दावबोधात्मकम् अनुपमिदं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनः उरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुभवनपुरे हन्तभाग्यं जनानाम्। नम्राणां सन्निधत्ते सततमपि पुरैस्तैरनभ्यर्थितानाभिः आर्तान् कामानजस्रं विदरसि परमानन्दसान्द्रां गतिं च। इत्थं निशेषलभ्यो निरवधिकफलपारिजातो हरे त्वं शूद्रं तं शक्रवाणी द्रुममभिलषति व्यर्थम् अर्तिव्रजोऽयम्। सूर्यस्पर्धिकिरीटमूर्ध्वतिलकत्प्रोद्भासि फालान्तरं कारुण्याकुलनेत्रमाद्रहसितोलासं सुनासापुडम् गण्ड्योदन्मकराभकुण्डलयुगं कण्डोज्ज्वलत्कौस्तुभं त्वद्रूपं वनमाल्यहारपडल श्रीवत्सदीप्रं भजे। केयूराङ्गदकङ्गणोत्तममहारत्नाङ्गुलीयाङ्गीद श्रीमद्बाहुचतुष्कसङ्गदगदा शङ्गारि पङ्गेरुखां काञ्चित् काञ्चन काञ्चिलाञ्चिदलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदामूर्तिं तवार्तिच्छिदम्। पठन्तो नामानि प्रमदपरसिन्धौ निपतिताः स्मरन्तो रूपं ते वरद कथयन्तो गुणगदाः चरन्तो भक्ता त्वयि खलु रमन्दे परममुन् अहं धन्यान् मन्ये समधिगति सर्वाभिलषितान्। विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसं भवक्षेत्रप्राप्तौ करमभिजते पूजनविधौ भवन्मूर्त्यालोके नयनमददे पादतुलसी परिक्राणे क्राणं श्रवणमभिदे चारुचरिते। श्रीहरे नमः। श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। ദശകം 32 മത്സ്യാവതാരം. പുരാ ഹയഗ്രീവ മഹാസുരേണ षष्ठान्तरादोद्यतकाण्डकल्पे निद्रोन्मुखब्रह्ममुखाधृतेषु वेदेष्वधिस्स किल मत्स्यरूपं सत्यव्रतस्य द्रमिलाधिभर्तुः नदीजले तर्पयदस्तदानीं कराञ्जलौ सज्ज्वलिताकृतस्त्वम् अदृश्यधा कश्चन बालमीनः क्षिप्तं जले त्वां चकितं विलोक्य निन्येम्बुपात्रेण मुनिस्वगेहं स्वल्पैरकोऽपि च कूपं वापीं सरश्चानशिषे विभो त्वं योगप्रभावाद् भवदाज्ञयैव निदस्ततस्त्वं मुनिनापयोधिं पृष्टो मुना कल्पदिदृक्षुमेनं सप्ताहमास्वेदी वदन्नयासीः प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुते भूद्मितले मुनीन्द्रः सप्तर्षिभिः साद्रमपारवारिण्युत्कूर्णना मानः शरणं ययौ त्वां दरां त्वदादेशगरीमवाप्तां नौरूपिणीमारुरुहंस्तदा ते तत्कम्बकम्ब्रेषु च तेषु भूयः त्वमम्बुदेराविरभूर्महीयान् चषाकृतिं योजनलक्षदीर्घां ददानमुच्चैस्तर तेजसं त्वां निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्यां त्वत्तुङ्गशृङ्गे तरणिं बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परं चोपदिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपं तं वैवस्वताख्यं मधुमानदानकं क्रोधादयग्रीवमभिद्रुतो भूः स्वत्तुङ्गशृङ्गक्षदवक्षसं तं निपाद्य दैत्यं निगमान् गृहीत्वा विरिञ्जये प्रीतहृदे ददानः प्रभज्ञनागारपते प्रभायाः। श्रीहरे नमः। श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।